तत्त्वज्ञः सर्वभूतानां योगज्ञः सर्वकर्मणाम् उपायज्ञो मनुष्याणां नरः पंडित उच्यते। पंडितपथम् अनुसरन्तः प्रियाः प्रेक्षकाः नमस्कारः। पुनरपि वार्तावल्याः नूतनम् अंकं प्रस्तोतुम् आगतः एषः अहं मुकुलः। दर्शकाः, एषा अहं लतापि नमस्करोमि तत्त्वज्ञानान्वितान् पंडितान् अर्थात् सदा कर्मलग्नान् भवतः सर्वान्। लते, जन्मना तु न कश्चन पंडितः भवति इति तु वयं जानीमः, परं पंडित शब्दस्य अर्थः कः इति तु साधारणतः न जानन्ति जनाः। आम् मुकुल, स्वार्थं परित्यज्य परार्थं जीवति तत्त्वज्ञानेन अन्वितः सन् यथाशक्ति च क्रियाशीलः भवति स वै पंडितः इति उच्यते। सुतरां सिद्धं सुभाषितम् एव श्रावितं भवत्या। दर्शकाः, अद्यतनं सुभाषितम् अपि पंडितानां लक्षण प्रख्यापकम् एव। मन्त्रिणां भिन्नसन्धाने भिषजां सान्निपातिके कर्मणि व्यज्यते प्रज्ञा स्वस्थे को वा न पंडितः। विपरीत परिस्थितियों में मंत्रियों या सभासदों की योग्यता का, दुस्साध्य रोग के उपचार के समय चिकित्सकों के अनुभव का तथा विशेष अवसर पर बुद्धि कौशल के प्रयोग का प्रदर्शन होना चाहिए, अन्यथा अच्छी स्थिति में भला कौन पंडित नहीं होता। The skill of ministers is known in an unfamiliar situation, of doctors in complicated disease, and wisdom when needed the most. Who's not a pandit in good times? शोभनम, यदा सर्वतः अधिकापेक्षा भवति तदा प्रज्ञायाः नाम प्रकृष्टस्य ज्ञानस्य प्रयोगः एव अस्माकमपि लक्ष्यं भवेत्। सत्यम्, इमाम् एव प्रज्ञां प्रवर्धयितुं वयं सततं जागतिकं घटनाक्रमं संक्षिप्य परं सावधानं प्रस्तुमः प्रवाहि वार्ता प्रभागद्वारा। शंघाई शिखर सम्मेलने प्रधानमंत्री अफगानिस्तान विषये जगत् काठोर्येण सन्दिष्टवान् यत् तत्रत्या नूतना व्यवस्था समावेशी स्वभावसंयुता नास्ति। तां मान्यतां प्रदातुं सर्वैः अपि देशैः सामूहिकचिन्तनं करणीयम्। तेन उक्तं यत् अफगान भूम्याः प्रयोगः जगति आतङ्कवाद प्रसारणाय न भवेत् इति। मानवीय सहायतार्थं तत्परं तावत् भारतम्। राष्ट्रव्यापिनः कोरोनारोधि सूच्यौषध प्रयोगाभियानस्य अन्तर्गतम् एकस्मिन्नेव दिवसे सार्धद्विकोटितः अधिकेभ्यः जनेभ्यः सूच्यौषधं प्रदाय इतिहासः सृष्टं गतः। प्रधानमन्त्रिणा सूच्यौषध प्रयोगाभियानं सफलतरं कर्तुं चिकित्सकाः, अनुसन्धानकर्तारः, प्रशासकाः, स्वास्थ्यपरिचारिकादयः, अग्रिमस्तरीयाः अन्ये कर्मकराः च धन्यवादवचसा सभाजिताः। केन्द्रीय मंत्रिमंडलेन स्वचालित तत्सम्बद्ध सहायक ड्रोनाधृतेभ्यः उद्योगेभ्यः उत्पादनादि सम्बद्धायाः विशेष योजनायाः घोषणा कृता। नागरिकोड्डयन मन्त्रिणा ज्योतिरादित्य सिन्धिया इत्येतेन उक्तं यत् उत्पादनक्षेत्रे ड्रोन निमित्तं 3 वर्षेषु प्रायशः 500 कोटि रूप्यकाणां निवेशः करिष्यते। अनेन प्रायः 10,000 वृत्तीनाम् अवसराः अपि उपलब्धाः भविष्यन्ति। उपराष्ट्रपति वेंकैया नायडू, प्रधानमंत्री नरेंद्र मोदी, लोकसभायाः अध्यक्षः ओम बिरलाः च देशस्य नवीनायाः संसत् टीवी नाम्न्याः वाहिन्याः शुभारम्भं कृतवन्तः। अन्ताराष्ट्रिय लोकतन्त्र दिवसस्य अवसरे अस्याः वाहिन्याः शुभारम्भः अभवत्। सर्वे आशां प्रकटितवन्तः यत् एषा वाहिनी लोकतन्त्रं दृढतरं करिष्यति। केन्द्रीय मंत्रिमंडलेन दूरसंचार क्षेत्रे 14 संरचनात्मक प्रक्रिया संबद्धेभ्यः परिष्कारेभ्यः स्वीकृतिः दत्ता। एतेन कथञ्चित् अतिरिक्त कर प्रदानं समाप्यते, अतः दूरसंचार क्षेत्रस्य स्वचालितवर्गे पूर्णतः प्रत्यक्ष विदेशी निवेशेन एतत् क्षेत्रीयाधारभूताः संरचनाः अपि विकसिताः भविष्यन्ति इति साकल्येन आकल्यते। अफगानिस्ताने विरोध प्रदर्शनक्रमः निरन्तरं जायमानः। तत्रत्य प्रशासनेन साहाय्यार्थं पुनः सर्वे देशाः सन्ति प्रार्थिताः। सूचनानुसारं प्रशासनसम्बद्धयोः हक्कानी बरादर समर्थकयोः मध्ये विवादः समक्षमागतः।
ऑस्ट्रेलिया, संयुक्त राज्य अमेरिका, ब्रिटेन देशैः सम्मिल्य एकस्याः नूतन सुरक्षा सहभागितायाः घोषणा कृता। अस्यां सहभागितायां प्रौद्योगिकी क्षेत्रीय सम्बद्धानाम् आह्वानानां सम्मुखीकरणस्य विषये बलं प्रदास्यते। अस्याः सहभागितायाः उद्देश्यं हिन्द प्रशान्त क्षेत्रे शान्तिस्थापनम् अथ परमाणूर्जा सञ्चालित जलान्तःपोत विकास कार्य सम्पादनम् अपि। क्रिकेट क्रीडायाः साम्प्रतिक श्रेष्ठ क्रीडकेषु एकतमः विराट कोहली 20x20 विश्वचषक प्रतियोगितायाः अनन्तरम् एतत् क्रीडा प्ररूपस्य नायकत्वं त्यक्ष्यते इति सः स्वयमेव उद्घुष्टवान्। सः उक्तवान् यत् दलेन सह पूर्ववदेव तदीयं योगदानं भविष्यति। तावत् स्वीये नेतृत्वकाले सहयोगप्रदर्शकान् प्रति तेन कृतज्ञता अपि प्रकटिता। दर्शकाः, यथा संस्कृतेन अनुप्राणिता संस्कृतिः अस्मान् परम तत्त्वज्ञानम् अवबोधयति, तथा एव इयं मातरं मातृभूमिं च प्रति समर्पणभावं शिक्षयति। आम्, एतया एव राष्ट्रभक्तिभावनया प्रेरिताः अनेके राष्ट्रसेवाव्रतिनः अस्माकं राष्ट्रे सम्भूताः। तेषु एव एकः अद्वितीयः सेवाव्रती आसीत् राजा महेन्द्रप्रतापः। तर्हि अद्य राज्ञः महेन्द्रप्रतापस्य प्रशंसनीयं चरितं जानीमः अनया संक्षिप्तीकृतया प्रस्तुत्या। राजा महेन्द्र प्रताप सिंहः न केवलं भारतीये स्वातन्त्र्य संग्रामे इतिहासे वीरवररूपेण एव प्रसिद्धः, अपि तु सः लेखक, वार्ताहर, समाजोद्धारक, दानवीररूपेण अपि संस्मर्यते। आर्यन पेशवा इत्येतदुपनामद्वारा अपि सुप्रसिद्धः महेन्द्र प्रताप सिंहः पश्चिमोत्तर प्रदेशस्थस्य हाथरस जनपदस्य मुरसानाख्य क्षेत्रस्य आसीत् राजा। तदीयं जन्म 1886 तमे वर्षे अभवत्। देशं स्वतन्त्रीकर्तुं तेन जाटराजेन महेन्द्र प्रताप सिंहेन सर्वस्वमेव आसीत् अभ्यर्पितम्। अत एव एतन्नाम्ना यत्किमपि ऐतिह्यं समीक्षेत चेत् तत्र तत्सम्बद्धं सङ्घर्षविवरणमेव प्राप्येत। नूनं हि तस्य राज्ञः राष्ट्राय सर्वसमर्पणकारणात् तदीय कुटुम्बवर्गः अपि बहुकष्टकरीं स्थितिम् अनुभूतवान्। अनतिचिरमेव राधाष्टम्याः अवसरे प्रधानमन्त्री नरेन्द्र मोदी अलीगढे स्वातन्त्र्यवीरवरस्य शिक्षाविदः समाजोद्धारकस्य च राज्ञः महेन्द्र प्रताप सिंहस्य सम्माने राज्यस्तरीय विश्वविद्यालयस्य शिलान्यासम् आचरितवान्। अत्रावसरे प्रधानमन्त्री राज्ञः महेन्द्र प्रताप सिंहस्य अविस्मरणीयं योगं प्रशंस्य विज्ञापितवान् यत् कथमिव तेन भारतस्य स्वतन्त्रतायै, स्वतन्त्रतायाः पश्चात् च समाज, शिक्षा, देशादीनाम् अभ्युन्नत्यर्थं बहुविधकार्याणि सम्पादितानि। राज्ञा महेन्द्र प्रताप सिंहेन तु वृन्दावने गुरुकुलस्थापनार्थम् अथ अलीगढ़ मुस्लिम विश्वविद्यालय संस्थापनार्थं च भूमिदानमपि कृतमासीत्। प्रधानमन्त्रिणा अत्र उक्तं यत् देशस्य दौर्भाग्यम् एव एतत् यतः स्वातन्त्र्यसमर्जनात् पश्चात् अपि ईदृशाः राष्ट्रनायकाः भारतीय नववंशक्रमसम्मुखं परिचयाय तथा नानीताः। कि आजादी के बाद ऐसे राष्ट्र नायक और राष्ट्र नायिकाओं की तपस्या, इस तपस्या से देश की अगली पीढ़ियों को परिचित ही नहीं कराया गया। 20वीं सदी की उन गलतियों को आज 21वीं सदी का भारत उन गलतियों को सुधार रहा है। स्वतन्त्रता संग्रामक्रमे राज्ञा महेन्द्र प्रताप सिंहेन यदा अफगानिस्ताने भारतस्य अन्तः प्रशासनम् आसीत् संघटितं, तदा आङ्ग्लेयाः अवमाननावशात् भूताः क्रुद्धाः। एतस्मादेव कारणात् तात्कालिकः हाथरस जानपदः साम्राज्याधिकारः अपि ततः निस्सारितं गतः। एवं राजत्वमपि ततः दूरं गतम्।
सत्यपि एवं देशस्य स्वतन्त्रतायाः पश्चात् एतत् घटनाक्रमम् उद्दिश्य यदा संसदि चर्चा जाता तदा पुनरपि तस्मै वीरवराय राज्ञे महेन्द्रप्रतापसिंहाय तदीय सम्पत्त्यधिकारः प्रतिष्ठापूर्वकं प्रदत्तं गतः। गिरीशमिश्र विहितं नारायणदत्तानोदितं वार्तावली वृत्तं DD न्यूज़। प्रेक्षकाः, भारतभूमिः न केवलं वीराणाम् अतुल्यबलेन एव अपितु विदुषां तपोबलेन च प्रतियुगं जाता समृद्धा। एतेन एव स्मरामि यत् साम्प्रतं गिर्वाणवाण्याः समुपासकेन एकेन विदुषा समं गृहीतं साक्षात्काराङ्कनं प्रस्तोतव्यम् अस्ति। लते, अस्मिन् पर्याये कः अस्ति विद्वांसः इति बोधयतु दर्शकान्। दर्शकाः, अद्य साक्षात्कारक्रमे अस्माकं पुरतः विराजते वरिष्ठः संस्कृतप्राध्यापकः, अस्मदीय गीतानुवादस्पर्धायां च बहुवारं विजेतृरूपेण चितः विन्ध्याचलापरपर्यायः विन्ध्याचल पाण्डेय वर्यः। शैक्षणिक प्राशासनिकानुभव संयुतस्य वरिष्ठ संस्कृत प्राध्यापकस्य विशेषतः अस्मदीय गीतानुवाद स्पर्धायाः वैजयन्ती विवर्धकस्य श्रीमतः विन्ध्याचल पाण्डेय वर्यस्य वार्तावल्यां हार्दिकं स्वागतम्। नमो नमः महोदय। भवतीभ्योऽपि नमो नमः। महोदय, मम प्रथमः प्रश्नः वर्तते यत् वार्तावल्यै भवता अनुदितानि आत्मप्रियानि गीतानि कानि? कृपया बोधयतु। अनुदितानि गीतानि सर्वाणि प्रियाणि, परन्तु चितेषु गीतेषु यत् प्रियमस्ति जनाञ्चित् नेत्रे मत्ते भङ्गिमाचते रिक्तदर्पणैव मनो मम रचितं रूपमस्मिन् तव। शोभनम्। महोदय, भवता वार्तावल्यै अनेकानि गीतानि अनुदितानि, तानि गीतानि लोकप्रियतामपि अभजन्। वार्तावल्यै कृतानां गीतानुवादानाम् अनुभवं कृपया प्रकाशयतु। एवम् अस्तु। यथा मया श्रुतं यत् एका स्पर्धा चलति वार्तावल्यां, तर्हि मया लब्धवकाशः प्रयासः अपि कृतः। तदर्थं कदाचित् तु काठिन्यम् एव अनुभूतं, यथा उर्दू शब्दानाम् अनुवादक्रमे, परन्तु तेषां गीतानां पुनः पुनः श्रवणं, तेषु गीतेषु प्रवेशनं, तेषां भावेषु प्रवेशनम् आवश्यकम् अस्ति। गीतानाम् अनुवादक्रमे भावानुवादस्य प्राधान्यं विद्यते, तदेव ध्येयम्। अतएव गीतं सुरुचिपूर्णं भवति,
लोकानां कण्ठेषु अग्राणि तिष्ठन्ति, अतएव प्रयासः तु विधेय एव। काठिन्यं दूरं गतम्, अनुवादः जातः, मया गीतं प्रेषितं, चीतं च। भवान् प्रतिष्ठितस्य झारखण्डे अवस्थितस्य नेतरहाटावासीय विद्यालयस्य भूतपूर्वः प्राचार्यः अपि। तत्रत्यां शिक्षण व्यवस्थाम् अथ संस्कृत प्राध्यापक रूपेण भवतः कार्यानुभव विषये अस्माकं दर्शकान् ज्ञापयतु। आम्, अस्माकं विद्यालयः तु विशिष्ट विद्यालयः अस्ति इति निष्प्रचम्। 54 अधिक 19शततमे स्थापितः अयं विद्यालयः। अत्र श्रमैव जयति इति सिद्धान्तं ध्यायन् एव सर्वाणि कार्याणि सम्पाद्यन्ते। कार्यक्रमाः तु नैकाः प्रचलन्ति। तत्र अन्त्याक्षरी प्रतियोगिता भवति। भोजनात् पूर्वं सर्वे छात्राः मन्त्रोच्चारणं कुर्वन्ति। स्वाध्यायात् पूर्वम् अपि मन्त्रोच्चारणं कुर्वन्ति। कदाचित् तु विश्वानि देव सवितर्, कदाचित् तु सहनौ अवतु या कुन्देन्दु इत्यादि मंत्र पुरस्सरं ते सर्वाणि कार्याणि साधयन्ति। अस्य विद्यालयस्य पूर्ववर्तिनः छात्राः देशे विदेशेष्वपि विविधां ख्यातिं पदं च अद्यापि शोभन्ते। ते सन्ति तत्र, विलसन्ति तत्र। अतएव अस्माकं विद्यालयः विशिष्टः अस्ति। अस्तु महोदय, अपि च नूतन शिक्षा नीतौ संस्कृतस्य भूमिका विषये भवान् किं चिन्तयति? अस्य विषये अपि स्वीय विचारान् प्रकटयतु। पुनः नवीनायां शिक्षा नीतौ मम उत्तरं यत् संस्कृतं तु वैकल्पिक रूपेण न शिक्षणीयं, कदापि न शिक्षणीयं। मातृभाषया सह एव संस्कृतस्य शिक्षणम्, आंग्लभाषायाः शिक्षणम् अथवा क्षेत्रीय भाषाम् आधृत्य शिक्षणं दातुं शक्यते। तर्हि न हानि वर्तते। अतएव संस्कृतस्य उपादेयता। संस्कृतं विना भारतं कदापि अग्रे सरितुं न शक्नोति। अतएव संस्कृतम् एव भारतस्य अभिज्ञानं। संस्कृतं वैकल्पिक रूपेण कदापि न शिक्षणीयम्। अस्तु, शोभनम्। भवान् पाश्चात्य काव्यशास्त्र मर्मज्ञः। तत्र विभिन्नाः काव्यप्रकाराः भवन्ति, यथा हाइकु, सोनेट इत्यादयः। तथैव संस्कृते अपि विभिन्नाः काव्यप्रकाराः विकसिताः, यथा मुक्तक, हिंदी चलचित्र गीतानुवादादयः। काव्यशास्त्र दृष्ट्या अस्यां दिशि भवान् कीदृशीं गतिं संस्कृतस्य पश्यति? काव्ये अभिव्यक्ति अपि भवति, अनुभूतिरपि भवति। अतएव अनुभूतेः प्राधान्यं यत्र राजते तदेव काव्यं ग्राह्यम्। आंग्ल भाषायां पाश्चात्य साहित्ये एलेजी, ओड, सोनेट, लिरिकल बैलेट्स बहुविधाः रचनाः विधाश्च प्रचलन्ति। भारते विशेषतया संस्कृत साहित्ये तु अनेकाः प्रवृत्तयः प्रचलन्ति पूर्वमेव। मुक्तक परंपरार्थी यथा कालिदासीयं ऋतुसंहारं, भर्तृहरिणा विरचितं शतकत्रयं, स्तुति काव्यानि च तानि सर्वाणि। नाटकेषु अपि जे श्लोकाः सन्निविष्टाः ते सर्वे मुक्तक रूपेण सन्निविष्टाः। तो ये जो हाइकू वगैरह जो है, ये हाइकूवत रचना सन्ति याः ताः सर्वे केवलम् अभिव्यक्ति प्रधानाः, न तु अनुभूति प्रधानाः। अत्र भयम् अस्ति, भाषायाः कृते भयम् अस्ति। अतः गीतानुवादे यथा मम चिन्तनम् अस्ति, गीतानुवादे भावानुप्रवेशनं भवति। अतएव गीतानुवादस्य लोकप्रियता राजते एव। छन्दहीना हाइकू वर्तते। भारतीय परंपरायां छन्दसः महत्वं विद्यते। अतएव ये जापान देशीया हाइकूवत रचना भारते श्लाघ्या न अस्ति। स्वर्गीय पट्टन झा महोदयेन हाइकू इति परंपरा प्रचलिता। बहुजनाः अस्मिन् संनियुक्ताः अपि सन्ति, परन्तु मम दृशा इयं परंपरा श्लाघ्या न। यथा हाइकूवत संस्कृते एकः सद्यः रचिता रचना
गंडूस जल मात्रेण शफरी फरफरायते इयम लोकोक्ति वर्तते। छिछला ज्ञान अधजल गगरी छलकत जाए। गंडूस जल मात्रेण सफरी फरफरायते पुरतः एका गौ मडमडायते। सामने एक गौ को कोई मड़ोर रहा है। किम एवं सुखम अनुभूयते किम इदम हाइकु कथ्यते न कथ्यते। इयम तु अभिव्यक्ति इयम अनुभूति न। तरहि गतस्तमर्कः मंदम मंदम। सूरज डूब गया धीरे धीरे। गतस्तमर्कः मंदम मंदम रजनी तुष्णिम आयाति एवं खलु दुखम इव। हाइकुवत रचना विद्यते। प्रयोगा कर्तुम शक्यते हानि न विद्यते। भाषा प्रसारणस्य कृते संवाद स्थापनस्य कृते हाइकुवत रचनायाः प्रयोगः कर्तुम शक्यते मम आपत्ति न। परंतु तत्तु काव्यं कथितुं न शक्यते। अस्तु महोदय, वार्तावल्यै स्वीय समयः दत्तः, तस्य कृते बहु धन्यवादः। नमो नमः। सदलं वार्तावली समूहम् अहं कृतज्ञतां प्रति कृतज्ञतां ज्ञापयामि। साधु सम्यक् प्रतिपादितम् आचार्येण। लते स्पर्धा विजेत्री नाम्नः उद्घोषः अपि अद्य अस्ति प्रतिपाद्यः। तेरे नाम का दीवाना इत्येतस्य गीतस्य मौलिकानुवादार्थम् एतस्मिन् क्रमे सपरिष्कारं पुनः विजेत्री अस्ति चिता डॉक्टर एच पूर्णिमा वर्या। कोटिशः वर्धापनानि भवत्यै। इदं संस्कृतीकृतं संशोधितं च गीतं स्वीय स्वरेण अलङ्करोति गायकः शंभुप्रसाद मिश्रः। तव नाम द्वारोन्मत्त तेन्वीष्यते गेहम्। तव नाम द्वारोन्मत्त तेन्वीष्यते गेहम्। यत्कटाक्ष हृदनुरक्तम् तमन्वीष्यति कटाक्षं। तव नाम द्वारोन्मत्तस्तेन्वीष्यति गेहम्। आह्वानं हृदस्तु त्वं परिचिनुहि प्रेयासं मां चावजानीहि। आह्वानं हृदस्तु त्वं परिचिनुहि प्रेयासं मां चावजानीहि। स्वल्पतारको निशोऽयम् अन्विषन् हि उषसमेकं। तव नाम द्वारोन्मत्तस्तेन्वीष्यति गेहम्। दर्शकाः गीतानुवादस्य एतस्याः श्रृङ्खलायाः यथावत् प्रवर्तनाय अग्रिमम् अभिनवं गीतम् उपस्थाप्यते अत्र। रंगीला रे तेरे रंग में यूं रंगा है मेरा मन।
अस्य गीतस्य गेयतानुकूलः मौलिकः अनुवादः संस्कृतरसास्वादकैः सर्वैः अस्य मासस्य 27 दिनाङ्कं यावत् अस्मभ्यं प्रेषणीयः। निर्णयः तावत् अग्रिममासस्य 2 दिनाङ्के घोषयिष्यते। प्रियाः दर्शकाः, अनूदितं संस्कृतगीतम् अथ स्वप्रतिक्रियां च प्रेषयितुम् अस्मदीयम् अन्तर्जालीयसङ्केतादिकम् अवधारयन्तु भवन्तः। अधुना तु लते अस्य अङ्कस्य विरामकालः समीपम् आगतः। दर्शकाः, अग्रिमे अङ्के नूतनं घटनाजातं सङ्गृह्य पुनः उपस्थास्यामः। आज्ञापयन्तु तावत् आगामि सप्ताहे पुनः आगन्तुम्। नमो नमः। पुष्पेषु गन्धो वर्णो यथा त्वं मां तथा श्नो निगूहेथा। पुष्पेषु गन्धो वर्णो यथा त्वं मां तथा श्नो निगूहेथा। ततप्यते मे हृदयम् प्रेम्णो निशन्नुपात्रं तव नाम द्वारोन्मत्तस्तेन्विष्यति गेहं यत्कटाक्ष हृदनुरक्तम् तमन्विष्यति कटाक्षं तमन्विष्यति कटाक्षं तमन्विष्यति कटाक्षम्।